प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः। षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः। षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः। षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च
सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं
पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडिर्मासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशय षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडिर्मासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशय षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडिर्मासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशय षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडिर्मासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशय षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरी
गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं य पठ्ये नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भिमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं य पठ्ये नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भिमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं य पठ्ये नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भिमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं
च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं य पठ्ये नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं य पठ्ये नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं य पठ्ये नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्ण तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नवानि श्रीसन्ध्यं य पठ्ये नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं
पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडिर्मासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशया षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडिर्मासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशया षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडिर्मासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशया षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपति स्तोत्रं षडिर्मासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशया षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वया समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणम्य शीर्षां देवं
गौरीपुत्रं विनायकं भक्तावासं स्मरेभित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नवानि श्रीसन्ध्यं य पठ्ये नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षडर्भमासे फलं लभेत् स्वतः सुरेण सिद्धिं च लभते नात्र संशयः षष्ठभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः।